भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत पंचम स्कंध चल रहा है और आज है 21वां अध्याय। ज्योतिष चक्र सूर्य रथ मंडल वर्णनम। श्री शुक उवाच। एतावानेव भूबलयस्य सन्निवेशः प्रमाणलक्षणतो व्याख्यातः। एतेन हि दिवो मण्डलमानं तद्विद उपदिशन्ति यथा द्विदलयोर्निष्पावादीनां ते अन्तरेणान्तरिक्षं तदुभयसन्धितम्। यन्मध्ये गतो भगवांस्तपतां पतिस्तपन आतपेन त्रिलोकीं प्रतपत्येव भाषयत्यात्मभाषा स एष उद्गयन् दक्षिणायन वैश्वगतसंज्ञाभिर्मान्द्यशैघ्र्य समानाभिर्गतिभिरारोहणावरोहणसमानस्थानेषु यथा शवनम् अभिपद्यमानो मकरादिषु राशिषु होरात्राणि दीर्घरस्सु समानानि विधत्ते। यदा मेषु तुल्योर्वर्तते तदा होरात्राणि समानानि भवन्ति। यदा वृषभादिषु पंचसु च राशिषु चरति तदा हान्येव वर्धन्ते ह्रसति च मासिकैका घटिका रात्रिषु। यदा वृश्चिकादिषु पंचसु वर्तते तदा अहोरात्राणि विपर्याणि भवन्ति। यावद् दक्षिणायनमाहानि वर्धन्ते यावद् उद्गयनं रात्रयः। एवं नवकोटैकपञ्चाशल्लक्षणानि योजनानां मानसोत्तरगिरिपरिवर्तनस्योपदिशन्ति। तस्मिन्नेन्द्रियं पुरीं पूर्वस्मान् मेरोर्देवधानीं नाम दक्षिणतो यां संयमनीं नाम पश्चाद्वारुणीं निम्लोचनीं नाम उत्तरतः सौम्यां विभावरीं नाम तासूदयमध्याह्नास्तमये निशीथानीति भूतानां प्रवृत्ति-निवृत्ति-निमित्तानि समयविशेषेण मेरोश्चतुर्दशम्। तत्रत्यानां दिवसमध्यगत एव सदादित्यस्तपति सव्येनाचलं दक्षिणेन करोति। यत्रोदेति तस्य समानसूत्रनिपाते निम्लोचति यत्र क्वचन स्यन्देनाभितपति तस्य ह्यैष समानसूत्रनिपाते प्रश्वापयति तत्र गतं न पश्यन्ति ये तं समनुपश्येरन्। यदा चेन्द्रयाः पुर्याः प्रचलते पञ्चदशघटिकाभिर्याम्यां सम्पादककोटिद्वयं योजनानां सार्धद्वादशलक्षणानि साधिकानि चोपयाति। एवं ततो वारुणीं सौम्यामेन्द्रियं च पुनस्तथान्ये च ग्रहाः सोमदयो नक्षत्रैः सह ज्योतिश्चक्रे समभ्युद्यन्ति सह वा निम्लोचन्ति। एवं मुहूर्तेन चतुस्त्रिंशल्लक्षयोजनान्यष्टशताधिकानि सौरो रथस्त्रयीमयौषौ चतस्रसु परिवर्तते पुरीषु। यस्यैकं चक्रं द्वादशारं षड्नेमितॄणाभिः संवत्सरात्मकं समामनन्ति तस्याक्षो मेरोर्मूर्धनि कृतो मानसोत्तरे कृतेतरभागो यत्र प्रोतं रविरथचक्रं तैलयन्त्रचक्रवद् भ्रमन् मानसोत्तरगिरौ परिभ्रमन्ति। तस्मिन्नक्षे कृतमूलो द्वितीयोक्षश्चतुर्यमानेन संमितस्तैलयन्त्राक्षव बध्रुवे कृतोपरिभागः। रथनीडस्तु षट्त्रिंशल्लक्षयोजनायस्तत् उत्तरीयभागविशालः तावन्नेव रथयुगो यत्र ह्याच्छन्दोनामानः सप्तारुणयोजिता वहन्ति देवमादित्यं। पुरस्तात् सवितुर्
अरुणः पश्चाच्च नियुक्तः सौत्ये कर्मणि किलास्ते तथा बालखल्या ऋषियोऽङ्गुष्ठपर्वमात्राः षष्टिसहस्राणि पुरतः सूर्यं सूक्तवाकाय नियुक्ताः संस्तुवन्ति तथान्ये च ऋषयो गन्धर्वाप्सरसो नागा ग्रामण्यो यातुधाना देवा इत्येकैकशो गणाः सप्तचतुर्दशमासि मासि भगवन्तं सूर्यमात्मानं नानानामानं पृथङ् नानानामानः पृथक् कर्मभिर्द्वन्द्वश उपासते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ज्योतिश्चक्रसूर्यरथमण्डलवर्णनं नाम एकविंशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ द्वाविंशोऽध्यायः। ज्योतिश्चक्रसूर्यरथमण्डलवर्णनं यदेतद् भगवत् आदित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामतो राशीनामाभिमुखं प्रचलितं च प्रदक्षिणं भगवतोपवर्णितममुष्य वयं कथमनुमिमीमहीति सा होवाच यथा कुलालचक्रेण भ्रमता सह भ्रमतां तदाश्रयाणां पिपीलिकादीनां गतिरन्यैव प्रदेशान्तरेष्वप्युपलभ्यमानत्वादेवं नक्षत्रराशिभिरुपलक्षितेन कालचक्रेण ध्रुवं मेरुं च प्रदक्षिणेन परिधावता सह परिधावमानानां तदाश्रयाणां सूर्यादीनां ग्रहाणां गतिरन्यैव नक्षत्रान्तरे राश्यन्त्यरे चोपलभ्यमानत्वात् स एष भगवान् आदिपुरुष एव साक्षान्नारायणो लोकानां स्वस्ति आत्मानं त्रयीमयं कर्मविशुद्धिनिमित्तं कविभिरपि च वेदेन विजिज्ञास्यमानो द्वादशधा विभज्य षट्सु वसन्तादेशव्रतिषु थोपजोषमृतगुणान् विदधाति तमेतमिहि पुरुषास्त्रय्या विद्यया वर्णाश्रमाचारानुपथा उक्षावचैः कर्माभिराम्नातैर्योगवितानैश्च श्रद्धया यजन्तोऽञ्जसाश्रेयः समधिगच्छन्ति। अथ सा एष आत्मा लोकानां ध्यावा पृथिव्योरन्तरेण नभोबलस्य कालचक्रगतो द्वादशमासान् भुङ्क्ते राशिसंज्ञानसंवत्सरावयवान्मासः पक्षद्वयं दिवा नक्तं चेति सपादर्क्षक्त वयम् उपदिशन्ति यावता षठमंशं भुञ्जीत स वै ऋतुरित्युपदेश्यते संवत्सरावयवः। अथ च यावतार्धेन नभोवीथ्यां प्रचरति तं कालमयनं माचक्षते। अथ च यावन् भूमण्डलं स द्यावापृथिव्योर्मण्डलाभ्यां कार्त्स्येन सह भुञ्जीत तं कालं संवत्सरं परिवत्सरमिडावत्सरम् अनुवत्सरं वत्सरमिति भानुर्मान्द्यशैघ्र्यसमगतिभिः समामनन्ति। एवं चन्द्रमा अर्कगभस्तिभ्य उपरिष्टाल्लक्षयोजनत उपलभ्यमानोऽर्कस्य संवत्सर भुङ्क्तिं पक्षाभ्यां मासभुङ्क्तिं सपादर्क्षाभ्यां दिनेनैव पक्षभुक्तिमग्रचारी द्रुततरगमनो भुङ्क्ते। अथ चापूर्यमाणाभिश्च कलाभिरमराणां क्षीयमाणाभिश्च कलाभिः पितॄणाम् अहोरात्राणि पूर्वपक्षापरपक्षाभ्यां वितन्वानः सर्वजीवनिवः प्राणो जीवश्चैकमेकं नक्षत्रं त्रिंशता मुहूर्तैर्भुङ्क्ते। या एष षोडशकलाः पुरुषो भगवान् मनोमयो अन्नमयो अमृतमयो देवपितृमनुष्यभूतपशुपक्षिशरीरस्रपवीरुधां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति।
तत् उपरिष्टात् त्रिलक्षयोजनतो नक्षत्राणि मेरुं दक्षिणेनैव कालायन ईश्वरयोजितानि सहाभिजिताष्टाविंशति तत् उपरिष्टादुष्णा द्विलक्षयोजनत उपलभ्यते पुरतः पश्चात् सहैव बालकस्य गतिभिरर्कवच्चरति लोकानां नित्यदानुकूल एव प्रायेण वर्षयश्चारेणानुमीयते सवृष्टिविष्टम्भग्रहोपशमनः उशनसा बुधो व्याख्यातस्तत् उपरिष्टाद् द्विलक्षयोजनतो बुधः सोमसुत उपलभ्यमानः प्रायेण शुभकृद्येद्यार्काद् व्यतिरिच्येत तदा तिवाताभ्रप्रायानावृष्टयाधिभयमांसस्ते अत ऊर्ध्वमङ्गारकोऽपि योजनलक्षद्वितय उपलभ्यमानस्त्रिभिस्त्रिभिः पक्षैरेकैकशो राशीन् द्वादशानुभुङ्क्ते यदि न वक्रेणाभिवर्तते प्रायेणाशुभग्रहोऽघसंसः तत् उपरिष्टाद् द्विलक्षयोजनान्तर्गतो भगवान् बृहस्पतिरेकैकस्मिन् राशौ परिवत्सरं चरति यदि न वक्रः स्यात् प्रायेणानुकूलो ब्राह्मणकुलस्य तत् उपरिष्टाद्योजनलक्षद्वयात् प्रतीयमानः शनैश्चर एकैकस्मिन् राशौ त्रिषण्मासान् विलम्बमानः सर्वाणि पौवानुपर्येति तावद्भिरनुवत्सरैः प्रायेण हि सर्वेषां शान्तिकरः तत् उत्तरस्मादृशय एकादशलक्षयोजनान्तर उपलभ्यते या एवं लोकानां समनुभावयन्तो भगवतो विष्णोर्यत्परमं पदं प्रदक्षिणं प्रक्रमन्ति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ज्योतिश्चक्रवर्णने द्वाविंशोऽध्यायः। हरि ओं तत्सत्। श्रीकृष्ण अर्पणमस्तु। बोलो वृंदावन बिहारी लाल की जय। अथ त्रयोविंशः अध्यायः। शिशुमारसंस्थावर्णनं। श्रीशुक उवाच अथ तस्मात् परस्त्रयोदशलक्षयोजनान्तरतो यत्तद्विष्णोः परमं पदमभिवदन्ति यत्र हा महाभागवतो ध्रुव औत्तानपादिरग्निनेन्द्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः स बहुमानं दक्षिणतः क्रियमाण इदानीमपि कल्पजीविनामाजीव्य उपास्ते तस्येहानुभाव उपवर्णितः। सा हि सर्वेषां ज्योतिर्गणानां ग्रहनक्षत्रादीनां निमिषेणाव्यक्तरंहसा भगवता कालेन भ्राम्यमाणानां स्थाणुरिवावष्टम्भ ईश्वरेण विहिता शश्वदौ भासते। यथा मेढीस्तंभ आक्रमण पशवः संयोजितास्त्रिभिस्त्रिभिः सवनैर्यथास्थानं मण्डलानि चरन्त्येवं भगणाग्रहादय एतस्मिन् अन्तर्बहिर्योगेन कालचक्र आयोजिता ध्रुवमेवावलम्ब्य वायुनोदीर्यमाणा आकल्पान्तं परिचक्रमन्ति नभसि यथा मेघाः सेनादयो वायुवशाः कर्मसारथयः परिवर्तन्ते एवं ज्योतिर्गणा प्रकृतिपुरुषसंयोगानुगृहीताः कर्मनिर्मितगतयो भुवि नापतन्ति। केचनैतज्ज्योतिर्नीकं शिशुमारसंस्थानेन भगवतो वासुदेवस्य योगधारणायाम् अनुवर्णयन्ति। यस्य पुच्छाग्रे वाक्शिरसः कुण्डलीभूतदेहस्य ध्रुव उपकल्पितस्तस्य लाङ्गूले प्रजापतिरग्निरिन्द्रो धर्म इति पुच्छमूले धाता विधाता च कट्यां सप्तर्षयः तस्य दक्षिणावर्त कुण्डलीभूतशरीरस्य यान्य उदगयनानि दक्षिणपार्श्वे तु
नक्षत्राण्य उपकल्पयन्ति। दक्षिणायनानि तु शव्ये यथा शिशुमारस्य कुण्डलाभोगसन्निवेशस्य पार्श्वयोरुभयोरप्यवयवाः समसंख्या भवन्ति। पृष्ठे त्वज वीथि आकाशगङ्गा चोदरतः। पुनर्वसुपुष्यौ दक्षिणवामयोः शून्योरार्धश्लेषे च दक्षिणवामयोः पश्चिमयोः पादयोरभिजित् उत्तराषाढे दक्षिणवामयोर्नासिकयोर्यथासङ्ख्यं श्रवणपूर्वाषाढे दक्षिणवामयोर्लोचनयोर्धनिष्ठामूलं च दक्षिणवामयोः कर्णयोर्मघादीन्यष्ट नक्षत्राणि दक्षिणायनानि वामपार्श्वं कृषु युञ्जीत। तथैव मृगशीर्षादीन्युदगयनानि दक्षिणपार्श्वं कृषु प्रातिलोम्येन प्रयुञ्जीत। शतभिषा ज्येष्ठे स्कन्धयो दक्षिणवामयोरन्यसेत्। उत्तराह्नावगस्तिर्धराह्नौ यमो मुखेषु चाङ्गारकः शनैश्चर उपस्थे बृहस्पतिः ककुदि। वक्षस्यादित्यो हृदये नारायणो मनसि चन्द्रो नाभ्यामुष्णा स्तनयोरश्विनो बुधः प्राणापानयो राहुर्गले केतवः सर्वाङ्गेषु रोमसु सर्वे तारागणाः। एतदुहैव भगवतो विष्णुः सर्वदेवतामयं रूपम् अहरहः सन्ध्यायां प्रयतो वाग्यतो निरीक्षमाण उपतिष्ठेत। नमो ज्योतिर्लोकाय कालायनाय अनिमिषां पतये महापुरुषायाभिधीमहीति। ग्रहर्क्षतारामयमाधिदैविकं पापापहं मन्त्रकृतां त्रिकालं नमस्यतः स्मरतोऽवति त्रिकालं नश्येत तत्कालजमाशु पापम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमे स्कन्धे शिशुकुमारसंस्थावर्णनं नाम त्रयोविंशोऽध्यायः। हरि ओं तत्सत्। श्रीकृष्णार्पणम् अस्तु। बोलो वृंदावन बिहारी लाल की जय। अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच अधस्तात् सवितुर्योजनायुते स्वरभानुर्नक्षत्रवच्चरतीत्येके योषावमरत्वं ग्रहत्वं चालभत भगवदनुकम्पया स्वयमसुरापसदः संहिकेयो ह्यतदर्हस्तस्य तात जन्म कर्माणि चोपरिष्टाद् यदस्तरणेर्मण्डलं प्रतपतस्तत् विस्तरतो योजनायुतमाचक्षते। 12,000 सोमस्य 13,000 राहुर्यः पर्वणि तद्व्यवधानकृद्वैरानुबन्धः सूर्याच्चन्द्रमसावभिधावति। तन्निशम्योऽभियत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दयितमस्त्रं तत्तेजसा दुर्विशहं मुहुः परिवर्तमानमभ्यवस्थितो मुहूर्तमुद्विजमानश्चकितहृदय आरादेव निवर्तते तदु परागमिति वदन्ति लोकाः। ततोऽधस्ताच्सिद्धचारणविद्याधराणां सदनानि तावन्मात्र एव राहुषे ततोऽधस्ताद्यक्षरक्षः पिशाचप्रेतभूतगणानां विहाराजिर्मन्तरिक्षं यावद्वायुः प्रवाति यावन्मेघा उपलभ्यन्ते। ततोऽधस्ताक्षतयोजनान्तर इयं पृथिवी यावद्धंसभासस्येन सुपर्णादयः पतत्रिप्रवरा उत्पतन्तीति उपवर्णितं भूमिर्यथा सन्निवेशावस्थानं
वनेरप्यधस्तात् सप्त भूविवरा एकैकशो योजनायुतान्तरेणां यां विस्तारेणोक्लृप्ता अतलं वितलं श्रुतलं तलातलं महातलं रसातलं पातालम् इति एतेषु हि बिलस्वर्गेषु स्वर्गादप्य अधिककामभोगैश्वर्ये आनन्दभूतिभिः सुसमृद्धभवनोद्याना क्रीडविहारेषु दैत्यदानवकाद्रवयेया नित्यप्रमुदितानुरक्तकलत्रापत्यबन्धुसुहृदनुचरा गृहपतय ईश्वरादप्य प्रतिहितकामा मायाविनोदा निवसन्ति येषु महाराजमयेन मायाविना विनिर्मिता पुरो नानामणिप्रवरप्रवेकविरचितविचित्रभवनप्राकार गोपुरसभाचैत्य चत्वरायतनादिभिः नागासुरमिथुनपारावतशुकसारिकाकीर्ण कृत्रिमभूमिभिर्विवरेश्वरग्रहोत्तमैः समलङ्कृताश्चकाशति उद्यानानि चातितरां मनेनेन्द्रियानन्दिभिः कुसुमफलस्तबककिसलयावन्तरुचिरविटपविटपिनां लताङ्गगालिङ्गगीतानां श्रीभिः समिथुनविविधविहङ्गं जलाशयानामम् अमलजलपूर्णानां झषकुल्लोल्लङ्घन क्षुभितनीरजकुमुद कुवलय कल्हार नीलोत्पललोहितशतपत्रादि वनेषु कृतनिकेतनानाम् एकविहाराकुलमधुरविविधवनादिभिरिन्द्रियोत्सवैरमरलोकश्रियम् अतिशयितानि यत्र हा वावना भयमहोरात्रादिभिः कालविभागैरुपलक्ष्यते यत्र हि महाहि प्रवरशिरोमणयः सर्वं तमः प्रबाधन्ते नव एतेषु वसतां दिव्यौषधिर्सरसायनान् पानस्नानादिभिराधयो व्याधयो वलिपलितजरादयश्च देहवैवर्ण्यदौर्गन्ध्यस्वेदक्लमग्लानिरिति वयोवस्थाश्च भवन्ति न हि तेषां कल्याणानां प्रभवति कुतश्चन मृत्युर्विना भगवत्तेजश्चक्रापदेशात् यस्मिन् प्रविष्टे सुरवधूनां प्रायः पुंसवनानि भयादेव स्रवन्ति पतन्ति च अथातले मयपुत्रोऽसुरो बलो निवसति येन हवा इह सृष्टा षण्वर्तिर्मायाः काष्ठनाद्यपि मायाविनो धारयन्ति यस्य च जृम्भमाणस्य मुखस्तत्रस्य स्त्रीगणा उदपद्यन्त स्वैरिण्यः कामिन्यः पुंश्चल्य इति या वै विलायनं प्रविष्टं पुरुषं रसेन हाटकाख्येन साधयित्वा स्वविलासावलोकनानुराग स्मितसंलापोपगुहानादिभिः स्वैरं किल रमयन्ति यस्मिन् उपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहम् इत्ययुत महागजबलमात्मानम् अभिमन्यमानः कथते मदान्ध एव ततोऽधस्ताद्वितले हरो भगवान् हाटकेश्वरः स्वपार्षदभूतगणावृतः प्रजापतिसर्गोपब्रह्मणाय भवो भवान्या सह मिथुनीभूत आस्ते यतः प्रवृत्ता शरत्प्रवरा हाटकीनां भवयोर्वीर्येण यत्र चित्रभानुर्मातरिश्वना समिध्यमान ओजसा पिबन्ति तन्निष्ठयूतं हाटकाख्यं सुवर्णं भूषणेनासुरेन्द्रावरोधेषु पुरुषा सह पुरुषेभिर्धारयन्ति
ततोऽधस्तात् श्रुतले उदारश्रवाः पुण्यश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेनादितेर्लब्धकायो भूत्वा बटुवामनरूपेण पराक्षिप्त लोकत्रयो भगवदनुकम्पयैव पुनः प्रवेशित इन्द्रादिषु विद्यमानया सुसमृद्धया श्रियाभिजुष्टः स्वधर्मेणा आराधयमस्तमेव भगवन्तम् आराधनीयम् अपगतसाध्वश आस्तेऽधुनापि नो एवैतत् साक्षात्कारो भूमिदानस्य यत्तद्भगवते शेषजीवनिकायानां जीवभूतात्मभूते परमात्मनि वासुदेवे तीर्थतमे पात्र उपपन्ने परया श्रद्धया परम आदर्शमाहित मनसा सम्प्रतिपादितस्य साक्षाद् अपवर्गद्वारस्य यद् विलनिलयैश्वर्यम् यस्य हावावच्छुदपतनप्रस्खलनादिषु विवशशक्रन्नामाभिगृह्णन् पुरुषः कर्मबन्धनमञ्जसा विधनोति यस्य हैव प्रतिबाधनं मुमुक्षुवोऽन्यथैवोपलभन्ते तद्भक्तानामात्मवतां सर्वेषाम् आत्मन्यात्मद आत्मतयैव न वै भगवान् नूनम् अमुष्यानुजग्राह यदुत पुनरात्मानुस्मृतिमोषणं मायामयभोगैश्वर्यम् एवातनुतेति यत्तद् भगवतान् अधिगतान् योपायेन याञ्छलेनापहृत स्वशरीरवशेषितलोकत्रयो वरुणपाशैश्च सम्प्रति मुक्तो गिरिदर्यां चापविद्ध इति होवाच। नूनं बतायं भगवानर्थेषु न निष्णातो योषावेन्द्रो यस्य सचिवो मन्त्राय व्रत एकान्ततो बृहस्पतिस्तमतिहाय स्वयम् उपेन्द्रेण आत्मानं याचतात्मनं च आशिषो नो एव तद्दास्यमति गम्भीरवयसः कालस्य मनवन्तरपरिवृत्तं कियल्लोकत्रयमिदम् यस्यानुदास्यमेवास्मत्पितामहः किल बभ्रे न तु स्वपित्र्यं यदुता कुतो भयं पदं दीयमानं भगवतः परिमिति भगवतोपरते खलु स्वपितरि तस्य महानुभावस्यानुपथं मृजितकषायः को वास्मद्विधः परिहीण भगवद अनुग्रह उपजिगमिषतीति तस्यानुचरितम् उपरिष्टाद् विस्तरिष्यते यस्य भगवान् स्वयमखिल जगद्गुरुर्नारायणो द्वारि गदापाणिर्वतिष्ठते निजजनानुकम्पितहृदयो येनाङ्गुष्ठेन पदादस्कन्धरो योजनायुतायुतं दिग्विजयम् उच्चाटितः ततोऽधस्तात् तलातले मयो नाम दानवेन्द्रस्त्रिपुराधिपतिर्भगवता पुरारिणा त्रिलोकीशं चिकीर्षुणा निर्दग्धश्वपुरत्रयस्तत्प्रसादाल्लब्धपदो मायाविनामाचार्यो महादेवेन परिरक्षितो विगतसुदर्शनभयो महीयते ततोऽधस्तान् महातले काद्रवेयाणां सर्पाणां नैकशिरसां क्रोधवशोनां गणः कुहकतक्षककालीये सुषेणाधिप्रधानां महाभोगवन्तः पतत्रिराजाधिपतेः पुरुषवाहादन्वरतम् उद्विजमानाः स्वकलत्रापत्य सुहृत्कुटुम्बसङ्गेन क्वचित् प्रमत्ता विहरन्ति ततोऽधस्तादृशातले दैतेया दानवाः पडयो नाम निवातकवचाः कालेया हिरण्यपुरवासिन इति विबुधप्रत्यनीका उत्पत्त्या महौजसो महासाहसिनो भगवतः सकललोकानुभावस्य हरेरेव तेजसा प्रतिहत बलावलीपा विलेशया यो वसन्ति ये वै शर्मयेन्द्रदूत्या बागभिर्मन्त्रवर्णाभिरिन्द्राद्बिभ्यति
ततोऽधस्तात् पाताले नागलोकपतयो वासुकिप्रमुखाः शङ्खकुलिक महाशङ्खश्वेतधनञ्जयधृत राष्ट्रशङ्खचूडकम्बलाश्वतर देवदत्तादयो महाभोगिनो महामर्षा निवसन्ति येषामुहा वै पञ्चसप्तदशशतसहस्रशीर्षाणां फणासु विरचिता महामणयो रोचिष्णवः पातालविवरतिमिरनिकरं स्वरोचिषा विधमन्ति। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्।